गणेशाय नमः नारद उवाच शिरसा कृणशिरसादैवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामास्तसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपि गजवत्रं चतुर्थकं लम्बोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तमं नवमं बालचन्द्रं च दशमं एकादशम एकादशमगणपतिं द्वादशं तु गजाननम्

मासे फलं लभे सौवस्तनेन सिद्धिं च लभदे नात्र संशयः आस्तभ्य ब्राह्मणेभ्यश्च लिखित्वाय समर्पये विद्या तत्सविद्याभवेत् सर्वं गणेशस्य प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं स्तोत्रं सम्पूर्णम्